प्रीतिः कार्यात्मबुद्धिश्च प्रीतिः कार्यात्मबुद्धिश्च प्रीतिः कार्यात्मबुद्धिश्च ब्रह्माक्षरे गुरौ दृढा ब्रह्माक्षरे गुरौ दृढा ब्रह्माक्षरे गुरौ दृढा प्रत्यक्ष भगवद्भावात् प्रत्यक्ष भगवद्भावात् प्रत्यक्ष भगवद्भावात् सेव्योऽध्येयः स भक्तितः सेव्योऽध्येयः स भक्तितः सेव्योऽध्येयः स भक्तितः प्रीतिः कार्यात्मबुद्धिश्च ब्रह्माक्षरे गुरौ दृढा प्रत्यक्ष भगवद्भावात् सेव्योऽध्येयः स भक्तितः प्रीतिः कार्यात्मबुद्धिश्च ब्रह्माक्षरे गुरौ दृढा प्रत्यक्ष भगवद्भावात् सेव्योऽध्येयः स भक्तितः प्रीतिः कार्यात्मबुद्धिश्च ब्रह्माक्षरे गुरौ दृढा प्रत्यक्ष भगवद्भावात् सेव्योऽध्येयः स भक्तितः।